ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಈ ಬಾರಿ ಅಂದರೆ ಇವತ್ತು ಸುಬ್ರಹ್ಮಣ್ಯ ದೇವರ ದಿನವಾದ ಮಂಗಳವಾರದ ದಿನ ಸ್ಕಂದ ಷಷ್ಠಿ ಬಂದಿದೆ. ಷಷ್ಠಿಯ ಈ ದಿನ ನಾವು ಶ್ರೀ ಕಾರ್ತಿಕೇಯ ದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿ ವಿಶ್ವಾಸದಿಂದ ಬೆಳಿಗ್ಗೆ ಮತ್ತು ಸಂಜೆ ತಲಾ 108 ಬಾರಿ ಕೇಳಿದರೆ ಕಾರ್ತಿಕೇಯ ದೇವರ ಕರುಣೆ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ಈ ಮಂತ್ರದ ಎರಡನೇ ಸಾಲಿನಲ್ಲಿ ಅಂದರೆ ಪೂರ್ತಯೇ ಭವತಿ ವಾಂಛಿತ ಪಂಕ್ತೇಹೇ ಕೀರ್ತಯೇ ಚ ರಚಿತಾ ಮನುಜೇನ ಅನ್ನುವ ಸಾಲಿನಲ್ಲಿ ಈ ಮಂತ್ರವು ವಾಂಛಿತ ಪಂಕ್ತಿ ಅಂದರೆ ಎಷ್ಟೇ ಆಸೆಗಳಿದ್ರೂ ಅವುಗಳು ಪೂರ್ತಿಯಾಗ್ತವೆ ಮತ್ತು ಮನುಷ್ಯರಿಗೆ ಕೀರ್ತಿ ದೊರೆಯುತ್ತದೆ ಎಂದು ಹೇಳಲಾಗಿದೆ. ಜೊತೆಗೆ ಈ ಮಂತ್ರವು ನೀರಿನ ಕೊರತೆ ಬರದೇ ಇರುವ ಹಾಗೆ ನೋಡಿಕೊಳ್ಳುತ್ತದೆ ಮತ್ತು ಪಾಪಗಳು ಆಶು ನಾಶವಾಗುತ್ತವೆ. ಆಶು ಎಂದರೆ ತಕ್ಷಣ ಎಂದು ಅರ್ಥ. ಇವತ್ತು ಈ ವಿಡಿಯೋದಲ್ಲಿ ನಾವು ಶ್ರೀ ಕಾರ್ತಿಕೇಯ ದೇವರ ವಿವಾಹದ ಬಗ್ಗೆ ತಿಳಿದುಕೊಳ್ಳೋಣ. ಶ್ರೀ ವಿಷ್ಣು ದೇವರಿಗೆ ಅಮೃತವಲ್ಲಿ ಹಾಗೂ ಸುಂದರವಲ್ಲಿ ಅನ್ನುವ ಇಬ್ಬರು ಪುತ್ರಿಯರಿದ್ದರು. ಅವರಿಬ್ಬರು ಶ್ರೀ ಕಾರ್ತಿಕೇಯ ದೇವರನ್ನು ಪತಿಯನ್ನಾಗಿ ಪಡೆಯಲು ಹಲವಾರು ವರ್ಷಗಳ ಕಾಲ ಕಾರ್ತಿಕೇಯ ದೇವರನ್ನು ಕುರಿತು ತಪಸ್ಸು ಮಾಡಿದರು. ಅವರ ತಪಸ್ಸಿಗೆ ಮೆಚ್ಚಿ ಶ್ರೀ ಕಾರ್ತಿಕೇಯ ದೇವರು ಅಮೃತವಲ್ಲಿ ತಾಯಿಗೆ ದೇವಸೇನೆಯಾಗಿ ಅವತಾರ ತೆಗೆದುಕೊಳ್ಳಲು ಹೇಳಿದರು ಮತ್ತು ಸುಂದರವಲ್ಲಿ ತಾಯಿಗೆ ವಲ್ಲಿಯಾಗಿ ಅವತರಿಸಲು ಹೇಳಿದರು. ಈ ಅವತಾರಗಳಲ್ಲಿ ಶ್ರೀ ಸುಬ್ರಹ್ಮಣ್ಯ ದೇವರು ಅವರಿಬ್ಬರನ್ನೂ ಮದುವೆಯಾದರು. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ಶ್ರೀ ವಾಸುಕಿ ನಾಗರಾಜರ ತಾಯಿ ಯಾರು ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಸಿ ಕದ್ರು ತಾಯಿ. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಲಕ್ಷ್ಮೀ ಜೋಶಿ. ಲಕ್ಷ್ಮಿಯವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡ್ಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡೋಣ. ದೇವಸೇನೆ ತಾಯಿಯ ತಂದೆ ಯಾರು? ಎ ಇಂದ್ರದೇವರು, ಬಿ ಅಗ್ನಿದೇವರು, ಸಿ ವರುಣದೇವರು, ಡಿ ನಾಗದೇವರು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಮಂಗಳವಾರ ಷಷ್ಠಿ ವಿಶೇಷ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಶ್ರೀ ಕಾರ್ತಿಕೇಯಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ಕಾರ್ತಿಕೇಯ ಕರುಣಾಮೃತರಾಶೇ ಕಾರ್ತಿಕೇಯತಃ ಹೃದಾ ತವ ಪೂಜಾ ಪೂರ್ತಯೇ ಭವತಿ ವಾಂಛಿತ ಪಂಕ್ತೇಃ ಕೀರ್ತಯೇ ಚ ರಚಿತಾ ಮನುಜೇನ ವೃಷ್ಟಿಂ ಪ್ರಯಚ್ಛ ಷಣ್ಮುಖಮಯ್ಯಪಿ ಪಾಪೇ ಕೃಪಾಂ ವಿಧಾಯಾಶು. ಕಾರ್ತಿಕೇಯ ಕರುಣಾಮೃತರಾಶೇ ಕಾರ್ತಿಕೇಯತಃ ಹೃದಾ ತವ ಪೂಜಾ ಪೂರ್ತಯೇ ಭವತಿ ವಾಂಛಿತ ಪಂಕ್ತೇಃ ಕೀರ್ತಯೇ ಚ ರಚಿತಾ ಮನುಜೇನ ವೃಷ್ಟಿಂ ಪ್ರಯಚ್ಛ ಷಣ್ಮುಖಮಯ್ಯಪಿ ಪಾಪೇ ಕೃಪಾಂ ವಿಧಾಯಾಶು. ಕಾರ್ತಿಕೇಯ ಕರುಣಾಮೃತರಾಶೇ ಕಾರ್ತಿಕೇಯತಃ ಹೃದಾ ತವ ಪೂಜಾ ಪೂರ್ತಯೇ ಭವತಿ ವಾಂಛಿತ ಪಂಕ್ತೇಃ ಕೀರ್ತಯೇ ಚ ರಚಿತಾ ಮನುಜೇನ ವೃಷ್ಟಿಂ ಪ್ರಯಚ್ಛ ಷಣ್ಮುಖಮಯ್ಯಪಿ ಪಾಪೇ ಕೃಪಾಂ ವಿಧಾಯಾಶು. ಕಾರ್ತಿಕೇಯ ಕರುಣಾಮೃತರಾಶೇ ಕಾರ್ತಿಕೇಯತಃ ಹೃದಾ ತವ ಪೂಜಾ ಪೂರ್ತಯೇ ಭವತಿ ವಾಂಛಿತ ಪಂಕ್ತೇಃ ಕೀರ್ತಯೇ ಚ ರಚಿತಾ ಮನುಜೇನ ವೃಷ್ಟಿಂ ಪ್ರಯಚ್ಛ ಷಣ್ಮುಖಮಯ್ಯಪಿ ಪಾಪೇ ಕೃಪಾಂ ವಿಧಾಯಾಶು. ಕಾರ್ತಿಕೇಯ ಕರುಣಾಮೃತರಾಶೇ ಕಾರ್ತಿಕೇಯತಃ ಹೃದಾ ತವ ಪೂಜಾ ಪೂರ್ತಯೇ ಭವತಿ ವಾಂಛಿತ ಪಂಕ್ತೇಃ ಕೀರ್ತಯೇ ಚ ರಚಿತಾ ಮನುಜೇನ ವೃಷ್ಟಿಂ ಪ್ರಯಚ್ಛ ಷಣ್ಮುಖಮಯ್ಯಪಿ ಪಾಪೇ ಕೃಪಾಂ ವಿಧಾಯಾಶು. ಕಾರ್ತಿಕೇಯ ಕರುಣಾಮೃತರಾಶೇ ಕಾರ್ತಿಕೇಯತಃ ಹೃದಾ ತವ ಪೂಜಾ ಪೂರ್ತಯೇ ಭವತಿ ವಾಂಛಿತ ಪಂಕ್ತೇಃ ಕೀರ್ತಯೇ ಚ ರಚಿತಾ ಮನುಜೇನ. वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु। कार्तिकेय करुणामृतराशे कार्तिकेयतः हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन। वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायाशु।